Gurupyo Namaha. Welcome to your Divine Prayers channel. Let's chant together Sanskrit sloka with ease. For beginners who want to learn to chant this sloka can go through the link given in the description box. Today we will chant Sriman Narayaniyam, composed by Melpattur Narayana Bhattadri, who was a great devotee and scholar from Guruvayur, Kerala. Chanting Narayaniyam is believed to provide benefits like deepened spiritual connection with Lord Vishnu, reduced stress, improved mental well-being, a sense of peace and contentment, potential healing from physical ailments, and overall spiritual growth due to the devotional nature of the text, which narrates stories and praises of Lord Vishnu. Atha Saptamam Dasakam, that is, birth of Hiranyagarbha. एवं देवचतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योद्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं संसन्ति हिरण्यगर्भम् अखिलत्रैलोक्यजीवात्मकं यो भूत्स्वीतरजो विकारविकसन् नानाशिशुषारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खलु अनवाप्य विश्वविषयं चिन्ताकुलः तस्तिवान् तावत् त्वं जगतां पते तपतपेत्येवं हि वैहायसीं वाणीं येनम् अशिशवः श्रुतिसुकां कुर्वन्तपः प्रेरणाम् कोऽसौ माम् अवदत् पुमानिति जलापूर्णे जगन्मण्डले दीक्षुद्वीक्ष किमपि अनीक्षितवता वाक्यार्थम् उत्पश्यता दिव्यं वर्षसहस्रम् आततपसा तेन त्वम् आराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठम् एकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भयो बहिः शोकक्रोधविमोहसाध्वसमुखाः भावास्तु दूरं गताः सान्द्रानन्दजरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजाः हरिमनिष्यामावदातत्विषः नानाभूषणरत्नदीपितदिशः राजद्विमानालयाः भक्तिप्राप्ततदाविदोन्नतपदाः दिव्यन्ति दिव्याजनाः तत्ते धाम निरस्तसर्वशमलं वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैः अभिवृताः विद्युल्लतातुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिताशान्तरा त्वत्पादाम्बुजसौरभैककुतुकात् लक्ष्मीः स्वयं लक्ष्यते यस्मिन् विस्मयनीयदिव्यविभवा तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाढ्याकल्पदीप्राकृति
श्रीवत्साङ्कितमातकौस्तुभमनिच्छायारुणं कारणं विश्वेशां तव रूपम् ऐक्षतविधिः तत्ते विभो भातु मे कालाम्बोदकलाय कोमलरुचिचक्रेण चक्रं दिशाम् आरुन्वानम् उदारमन्दहसितस्यन्दप्रसन्नाननं राजत्कम्बुगदारिपङ्कजधर श्रीमद्भुजामण्डलं षष्ठुः तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् दुष्ट्वा संभृतसम्भ्रमः कमलभूः त्वत्पादपादोरुहे हर्षावेशवसंवदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तत् आपादय द्वैताद्वैतभवत्स्वरूपपरमिति आचष्ट तं त्वां भजे आताम्रे चरणे विनम्रम् अततं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिः बन्धोऽपि सञ्जायते इत्याभाष्यगिरं प्रतोष्य नितरां तच्चित्तगूढः स्वयं शुष्टौ तं समुदैरयः स भगवन् उल्लासय उल्लागताम् ॐ तत्सदिति श्रीमन्नारायणीये सप्तमं दशकं समाप्तम् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.